तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदिदमलमायेन मनसा महान्तः पश्यन्तः दधति परमानन्दलहरीं भवानी त्वं दासे मयि वितरदृष्टिं सकरुणां इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदा त्वया कृत्वा वामं वपुरपरितृप्तेन मनसा शरीरादं शम्भो अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाप्यामानं रं कुठिल शशिचूडालमकुटं जगत्सूते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदम् अनुगृह्णाति च शिवः तवाज्ञाम् आलम्ब्य क्षणचलितयोः भ्रूलतिकयः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्यावरचित तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन्मुकुलित करोतं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारे अस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्प शिल्पं सकलमपि मुद्रा विरचन गति प्रादक्षिण्यक्रमणम् अशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलम् आत्मार्पणदृशम् सपर्या पर्यायस्तव भवतु यन्मे विलसितम् सुधामपि आस्वाद्य प्रतिभय जरा मृत्युहरिणी विपद्यन्ते विश्वे विधिशतमकाद्या दिविशद करालं यक्ष्वेलं कबलितवतः कालकलन न शम्भोः तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभभिदः कटोरे कोटीरे
कलसि जहि जम्भारि मकुटं प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्ति विजयते स्वदेहोद्भूताभिः गृणिभिः अणिमाध्याभिः अभितः निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं त्रिनयतो महासंवर्ताग्निः विरचयति नी।